त्रैगुण्याद्भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतेऽपि सुखं कर्म चाहारभेदाः। त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं यदनुभजनतो वङ्कुसिद्धो भवेयम्। त्वय्येव न्यस्तचित्तः विचरन् सर्वचेष्टात्वदर्थम् त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान्। दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमान स्पर्धासूयादिदोषसततमखिलभूतेषु सम्पूजये त्वाम्। त्वद्भावो यावदेषु स्फुरति नवशदं तावदेवं ह्युपास्त्यं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम्। त्वद्धर्मस्याश्च तावत् किमपि न भगवन् प्रस्तुतश्च प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायोः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धम्। मार्कण्डेयो हि पूर्वं गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भटनिवहैर्द्रावयामास मृत्युम्। मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रा तीरे निन्ये तपश्चन्नतुलसुखरतिः षट्तुमन्वन्तराणि। देवेन्द्रः सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मपृश्यमानैर्न तु पुनरशकत्वज्जनं निर्जयेत्कः। प्रीत्या नारायणाख्यस्त्वमतनरसखः प्राप्तवानस्य पार्श्वम् तुष्ट्या तोष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवनोद्भक्तितृप्तान्तरात्मा माया दुःखानविज्ञस्तदपि मृगयते नूनमाश्चर्यहेतोः। या ते त्वय्यासु वाताकुलजलदगलत्तोयपूर्णातिघूर्णत् सप्तार्णो राशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः। दीनप्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम्। दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघम्। भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितत्वत्कटाक्षैः मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत्। गौर्या सार्धं तदग्रे पुरभिरथगतत्वत्प्रियप्रेक्षणार्थे सिद्धानेवाश्च दत्त्वा स्वयमयमजरा मृत्युतादीन् गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकत्वं ननु सकलनियन्तेति सुव्यक्तमासीत्। त्रयं शेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्योर्ध्वमूर्ध्वं ते भोऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः। तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्।